ઓમ નમઃ શિવાય. નમઃ શિવાય. નમઃ શિવાય. ઓમ નમઃ શિવાય. નમઃ શિવાય. ઓમ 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 જુમ ઓમ શાહ ઓમ ભૂવ ઓમ ભુવઃ ઓમ સ્વાહ ઓમ ત્રંબકં યજામહે સુગંધિં પુષ્ટિવર્ધનં ઉર્વારુકમિવ બંધનાન મૃત્યુર્મુક્ષીય મામૃતાत्. ઓમ સ્વાહ ઓમ ભુવઃ ઓમ ભૂવ ઓમ સઃ ઓમ જુમ ઓમ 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 જુમ ઓમ સઃ ઓમ ભુવ ઓમ ભુવઃ ઓમ સ્વાહ ઓમ ત્રંબકં યજામહે સુગંધિં પુષ્ટિવર્ધનં ઉર્વારુકમિવ બંધનાન મૃત્યુર્મુક્ષીય મામૃતાत्. ઓમ સ્વાહ ઓમ ભુવઃ ઓમ ભૂવ ઓમ સઃ ઓમ જુમ ઓમ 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 જુમ ઓમ સઃ ઓમ ભુવ ઓમ ભુવઃ ઓમ સ્વાહ ઓમ ત્રંબકં યજામહે સુગંધિં પુષ્ટિવર્ધનં ઉર્વારુકમિવ બંધનાન મૃત્યુર્મુક્ષીય મામૃતાत्. ઓમ સ્વાહ ઓમ ભુવઃ ઓમ ભૂવ ઓમ સઃ ઓમ જુમ ઓમ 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 જુમ ઓમ સઃ ઓમ ભુવ ઓમ ભુવઃ ઓમ સ્વાહ ઓમ ત્રંબકં યજામહે સુગંધિં પુષ્ટિવર્ધનં ઉર્વારુકમિવ બંધનાન મૃત્યુર્મુક્ષીય મામૃતાत्. ઓમ સ્વાહ ઓમ ભુવઃ ઓમ ભૂવ ઓમ સઃ ઓમ જુમ ઓમ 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 જુમ ઓમ સઃ ઓમ ભુવ ઓમ ભુવઃ ઓમ સ્વાહ ઓમ ત્રંબકં યજામહે સુગંધિં પુષ્ટિવર્ધનં ઉર્વારુકમિવ બંધનાન મૃત્યુર્મુક્ષીય મામૃતાत्. ઓમ સ્વાહ ઓમ ભુવઃ ઓમ ભૂવ ઓમ સઃ ઓમ જુમ ઓમ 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 જુમ ઓમ સઃ ઓમ ભુવ ઓમ ભુવઃ ઓમ સ્વાહ ઓમ ત્રંબકં યજામહે સુગંધિં પુષ્ટિવર્ધનં ઉર્વારુકમિવ બંધનાન મૃત્યુર્મુક્ષીય મામૃતાत्. ઓમ સ્વાહ ઓમ ભુવઃ ઓમ ભૂવ ઓમ સઃ ઓમ જુમ ઓમ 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 જુમ ઓમ સઃ ઓમ ભુવ ઓમ ભુવઃ ઓમ સ્વાહ ઓમ ત્રંબકં યજામહે સુગંધિં પુષ્ટિવર્ધનં ઉર્વારુકમિવ બંધનાન મૃત્યુર્મુક્ષીય મામૃતાत्. ઓમ સ્વાહ ઓમ ભુવઃ ઓમ
सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्।
मृत्युर्मुक्षीयमामृतात् ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् ॐ स्वाहा ॐ भुवः ॐ भूः ॐ सः ॐ झुं ॐ हं ॐ झुं ॐ सः ॐ भुः ॐ भुवः ॐ स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् ॐ